इन्द्रद्युम्नः पाण्ड्यकण्डादिराजः त्वद्भक्तात्मा चन्दनाद्रौ कदाचित् त्वत्सेवायां मग्नधीरालुलोके नैवागस्त्यं प्राप्तमातिथ्यकामम् कुम्भोद्भूतिः संभृतक्रोधभारः स्तब्धात्मा त्वं हस्तिभूयं भजेति शप्त्वाथैनं प्रत्यगात्सोऽपि लेभे हस्तीन्द्रत्वं त्वत्स्मृतिव्यक्तिधन्यम् दुग्धाम्बोधेर्मद्यभाजी त्रिकूटे क्रीडन् शैले यूतपोयं वशाभिः सर्वान् जन्तुन् अत्यवर्तिष्टशक्त्या त्वद्भक्तानां कुत्र नोत्कर्षलाभः स्वेनस्तेम्ना दिव्यदेशत्वशक्त्या सोऽयं खेदान् अप्रजानन् कदाचित् शैलप्रान्ते घर्मतान्तः सरस्यां यूथैः सार्धं त्वत्प्रणुन्नोभिरेमे हुहूस्तावद्देवलस्यापि शापा ग्राहीभूतस्तज्जले वर्तमानः जग्राह्येनं हस्तिनं पाददेशे शान्त्यर्थं हि श्रान्तिदोषी स्वकानां त्वत्सेवायां वैभवाद्दुर्निरोधं युध्यन्तं तं वत्सराणां सहस्रं प्राप्ते काले त्वत्पदैकाग्र्यसिद्ध्यै नक्राक्रान्तं हस्तिवर्यं व्यधास्त्वम् आर्तिव्यक्तप्राक्तनज्ञानभक्तिः शुण्डोत्क्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तं निर्विशेषात्मनिष्ठं स्तोत्रं श्रेष्ठं सोऽन्वगादीत्परात्मन् श्रुत्वा स्तोत्रं निर्गुणस्थं समस्तं ब्रह्मेशाद्यै नाहमित्यप्रयाते सर्वात्मा त्वं भूरिकारुण्यवेगात् तार्क्ष्यारूढः प्रेक्षितो भूः पुरस्तात् हस्तीन्द्रं तं हस्तपद्मेन धृत्वा चक्रेण त्वं नक्रवर्यं व्यदारीः गन्धर्वेऽस्मिन् मुक्तशापे सहस्ती त्वत्सारूप्यं प्राप्य देदीप्यते स्म एतद्वृत्तं त्वां च मां च प्रगेयो गायेत् सोऽयं भूयसे श्रेयसे स्यात् इत्युक्त्वा एनं तेन सार्धं गतस्त्वं दिश्म्यं विष्णो पाहि वातालयेश इति गजेन्द्रमोक्षवर्णनं षड्विंशं दशकम्।